नमः पार्जाय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्याय च कुल्याय च नमः शक्याय च भेन्याय च नमः सीतत्याय च प्रवाद्याय च नमः किद्वंशीलाय च शयनाय च नमः कापरदीने च पुलस्ताये च नमः ईरिन्याय च प्रपत्याय च नमः वृद्ध्याय च गोष्ठ्याय च नमस्तल्प्याय च वेद्याय च नमः विदध्याय च निवेद्याय च नमः काट्याय च गह्वरेष्ट्याय च नमः सुखियाय च हार्क्याय च नमः पार्कुंसमियाय च रजस्याय च नमो लोप्याय चोलमियाय च नमः ऊर्ध्याय च सूर्ध्याय च नमः पर्णाय च पर्णसादाय च नमः उद्गुरमाणाय च विघ्नते च नमः आकिदाते च प्रतिदाते च नमः इति कृतभ्यो